ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्दोष्टूयमानोऽप्यगुणो विभुर्विजयते पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते आत्मनेपदप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र नवदशः पाठः अथवा 19 पाठः गतपाठः प्रवृत्तः। अस्मिन् नवदशे पाठे विगतपाठेषु आरब्धं णेरणौ यत् कर्मणौ चेत् सकृतानाध्याने इति सूत्रम् आदाय एव वयं विशेषं पठितवन्तः। तत्र आदौ अस्माभिः कर्तृस्थभावकं धातुम् आदाय उदाहरणं दृष्टं। तत्रोक्तं पश्यन्ति भवं भक्ताः चाक्षुषज्ञानविषयं कुर्वन्ति इत्यर्थः। ततः प्रेरणांशत्यागे पश्यति भवः विषयो भवति इत्यर्थः। भवः विषयः भवति दर्शनक्रियायाः इति अर्थः तत्र भवति। ततः हेतुमण्णिच् एवं खलु दर्शयन्ति भवं भक्ताः। अत्रापि कः अर्थः? पश्यन्ति इत्यर्थः। कुतः अत्र णिच्चयः वर्तते? तस्य स्वस्य अर्थस्य त्यागः क्रियते। अथवा अत्र अयं स्वार्थिकः णिच् इत्यपि चुरादिगणस्य आकृतिगणत्वात् स्वीकुर्वन्ति इति सर्वमपि अस्माभिः तत्र पठितं व्याख्यायां। तदनन्तरं पुनर्णेऽर्थस्य अविवक्षायां दर्शयते भवः नाम णेऽर्थस्य अविवक्षा अत्र क्रियते, अतः दर्शयते भवः इति एतादृशम् उदाहरणं भवति। एवञ्च आहत्य अत्र चतस्रः कक्ष्याः अथवा चतस्रः अवस्थाः अथवा चत्वारः घट्टाः उदाहरणस्य अवगमनाय अस्माभिः सम्मुखीकर्तव्याः भवन्ति। एतेषां च अर्थाः अस्माभिः द्रष्टव्याः भवन्ति। णिचः क्वचित् प्रेरणार्थकस्य त्यागः क्रियते, क्वचित् णेऽर्थस्य अविवक्षा क्रियते। तद् इदं सर्वमपि विवक्षया भवति। प्रयोगं लक्ष्यीकृत्य च एतादृशविवक्षाकल्पनम् अविवक्षाकल्पनं प्रेरणांशत्यागादिकं च सर्वं क्रियते। अतः दर्शयते भवः इति णेरणौ यत्कर्मणौ चेत् सकृतानाध्याने इत्यनेन आत्मनेपदं भवति इति। ततः पाठकाः भ्रान्ताः न भवेयुः, उच्यमानः विषयः तेषां बुद्धिप्रविष्टः स्यात् इत्यदर्थम् अग्रे सारल्याय उक्तं ग्रन्थकारेण स्वयमेव यत् इह प्रथमतृतीययोः अवस्थयोः द्वितीयचतुर्थ्योश्च तुल्यः अर्थः। तत्र तृतीयकक्ष्यायां न तं क्रियासाम्ये अपि अणौ कर्मकारकस्य अणौ कर्तृत्वाभावात्, चतुर्थ्यां तु तं द्वितीयामादाय क्रियासाम्यात्। प्रथमायां कर्मणः भव इति इह कर्तृत्वात् नाम भव इत्येतस्य प्रकृते कर्तृत्वं भवति इति कृत्वा णेरणौ यत्कर्मणौ चेत् सकृतानाध्याने इत्येतस्य प्रकृते प्रवृत्तिः भवत्येव इति। ततः आरोहयते हस्ती इत्यपि अत्र उदाहरणान्तरं भवति। इदं च उदाहरणं कर्तृस्थक्रिया धातुं पुरस्कृत्य उच्यमानं भवति। पूर्वम् अस्माभिः कर्तृस्थभावकं धातुमादाय तत्र उदाहृतम्। इदं कर्तृस्थक्रियाम् आश्रित्य अत्र उदाह्रियमाणं वर्तते। अस्य उदाहरणस्य पठनारम्भमात्रम् अस्माभिः गते पाठे कृतम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। चतुर्थ्यां तु तङिति
णेरणौ इति प्रकृतसूत्रेण इति शेषः तदेवोपपादयति द्वितीयामादायेति। पश्यति भव इति द्वितीयकक्ष्यायां या चाक्षुषज्ञानविषयत्वापत्तिरूपा क्रिया तस्याः एव दर्शयते भव इति चतुर्थकक्ष्यायां ण्यन्तदृश्यर्थत्वादित्यर्थः। अनेन अणौ या क्रिया सैव चेण्ण्यन्तेन उच्येत इत्यंशः उपपादितः। अथ अणौ यत्कर्मकारकम् अणौ सचेत्कर्ता स्यादित्यंशम् उपपादयति प्रथमायामिति। पश्यन्ति भवं भक्ता इति प्रथमकक्ष्यायाम् अण्यन्तदृशिकर्मणो भवस्य दर्शयते भव इति चतुर्थकक्ष्यायां ण्यन्तदृशिकर्तृत्वाच्च इत्यर्थः। अथ कर्तृस्थक्रियधातुमुदाहरति एवम् आरोहयते हस्ती इत्यपि उदाहरणमिति। तत्र प्रथमकक्ष्यामाः आरोहन्ति हस्तिनं हस्तिपकाः इति। हस्तिनं पान्तीति हस्तिपकाः त एव हस्तिपकाः स्वार्थे कः। नाम उदाहरणे हस्तिपक इति शब्दः यः आयातः तच्छब्दस्य व्युत्पत्तिः व्याख्यात्र उक्ता। एतावत्पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे अत्र दृष्टः। अयम् अस्मत्क्रमे 19 पाठः आत्मनेपदप्रकरणस्यास्य प्रवृत्तः अभूत्। अधुना तावत् तिङन्ते आत्मनेपदप्रकरणस्यास्य अयं 20 पाठः आरब्धो भवति। अत्र तदेव णेरणौ यत्कर्मणौ इति एतस्य सूत्रस्य उदाहरणान्तरं पुरस्कृत्य वयं पठन्तः स्मः। अग्रे व्याख्याम् आदाय वयं पठिष्यामः। अधुना व्याख्याता अग्रे कथयन् अस्ति। नाम तत्र उदाहरणम् आरब्धं खलु, आरोहयते हस्ती। तत्र प्रथमा कक्षा अपि उक्ता किम्, आरोहन्ति हस्तिनं हस्तिपकाः। तत्र आम् उपसर्गपूर्वकस्य रुहधातोः अर्थः कः इति व्याख्याता कथयति। किं कथयति? उपरि भागाक्रमणानुकूलव्यापारः रुहेः अर्थः। नाम हस्तिनः उपरि भागः यः वर्तते तत्र आक्रमणानुकूलः आक्रमणजनकः नाम तस्य आक्रमणं भवतु। नाम तत्र गत्वा वयं तिष्ठेम, तदुपरि उपविशेम अथवा उपविशेत् कश्चन, तादृश क्रिया या भवति अथवा तादृश उपरि आरोहणानुकूलव्यापारविशेषः यः भवति सः अत्र नाम धातोः अर्थः भवति। उपरि भागाक्रमणानुकूलव्यापारः रुहेरर्थः। अग्रे किं कथयति पश्यामः व्याख्याता। तत्र प्रासादम् आरोहतीत्यादौ उपरि भागाक्रमणानुकूलव्यापारः सोपानगमनादिः। प्रासादस्य उपरि आरोहणं कुर्वन्ति खलु, तत्र तु उपरि भागं प्रति आक्रमणं क्रियते, नाम तत्र गम्यते। तर्हि तादृश आक्रमणानुकूलव्यापारः, तादृश आक्रमणजनकव्यापारः, व्यापारः नाम क्रिया का सोपानगमनादि। नाम सोपानैः गच्छामः वयं, तदा तस्य प्रासादस्य उपरि आक्रमणं नाम अस्माकं स्थितिः भवति, उपस्थितिर्वा भवति। अत्र तदपेक्षया किञ्चित् भेदः अस्ति। क्व? आरोहन्ति हस्तिनं हस्तिपकाः इत्यत्र तदेव कथयति। इह तु उच्चस्य हस्तिनः न्यग्भावनमेव उपरि भागाक्रमणानुकूलव्यापारो विवक्षितः। नाम उच्चः वर्तते हस्ती, तस्य न्यग्भावनमेव, नाम सः अधः किञ्चित् भवेत्, स्वयमेव भवति। तस्य नाम शिक्षणं तथा जातं भवति, अथवा शिक्षणं तथा तस्य कुर्वन्ति, एवं खलु। अतः न्यग्भावनमेव उपरि भागाक्रमणानुकूलः व्यापारः विवक्षितः वर्तते अत्र रुहधातोः।
प्रासादम् आरोहति इति तदपेक्षया ईषद् भेदः प्रकृते वर्तते इति भावः। तत् इतोपि स्पष्टीकरोति, तच्च नीचीकरणं, तं नीचम् आनयन्ति, नीचस्थितं भागम् आनयन्ति, इङ्गितेन वा अङ्कुशदर्शनेन वा कथञ्चित् वा अथवा आदेशेन वा अथवा शिक्षितः गजः स्वयमेव तथा करोति। अग्रे कथयति, अत्र उपरि भागाक्रमणानुकूलन्यग्भवनानुकूलः तदेव अङ्कुशादिना तस्य पातनं क्रियते। पातादिः व्यापारः। कथयति, उपरि भागाक्रमणानुकूलन्यग्भवनं फलं, तत् फलं वर्तते। तदाश्रयत्वात् नाम तद् आश्रयः कः? हस्ति, अतः हस्ति भवति कर्म, यतः फलाश्रयः कर्म भवति इत्युक्तं खलु। तदाश्रयत्वात् धस्ती कर्म भवति, एवं खलु। कथयति, तादृशव्यापाराश्रयत्वात् हस्तिपकाः कर्तारः अत्र वर्तन्ते इति भावः। इति प्रथमा कक्ष्या। आरोहन्ति हस्तिनं हस्तिपकाः इति प्रथमा कक्ष्या वर्तते। अतः उदाहरणमस्ति, आरोहयते हस्ति तावत्पर्यन्तं गन्तव्यमस्ति खलु। अतः तत्र चतस्रः अपि कक्ष्याः क्रमशः पश्यामः, अवगच्छेम। तद्वदेव यथा गते उदाहरणे चिन्तितं तद्वदेव। अग्रे कथयति व्याख्याता, अथ द्वितीयकक्ष्यामाः तत इति मूले उक्तं खलु। ततः आरोहति हस्ति, व्याख्याता कथयति, एषा द्वितीया कक्षा अस्ति। यथा पूर्वं द्वितीया कक्षा का आसीत्, पश्यति भवः, तद्वत् तत्र आरोहति हस्ति। कथयति, प्रेरणांशपरित्यागे, अत्रापि तद्वदेव प्रेरणांशपरित्यागः क्रियते। प्रेरणांशपरित्यागे सति उपरि भागाक्रमणानुकूलन्यग्भवनार्थकात् लटि आरोहति हस्ति इति भवति इत्यर्थः। एवं खलु। कथयति अग्रे, प्रेषणांशपरित्यागे फलितमाः न्यग्भवति इत्यर्थः। एवं खलु। यथा पूर्वं तत्र पश्यति भवः, प्रेरणांशत्यागे पश्यति भवः विषयो भवति, नाम भवः विषयः भवति इति भावः। तद्वत् प्रकृते आरोहति हस्ति इत्यस्य कोऽर्थः, न्यग् भवति इत्यर्थः। न्यग् भवति इति अर्थो भवति इति भावः, नीची भवति इति भावः। ततः कथयति, अथ तृतीयकक्ष्यामाः ततोऽणिजिति। मूले पश्यामः तृतीयां कक्ष्यां, ततोऽणिच आरोहयन्ति। एवं खलु। पूर्वमुक्तं दर्शयन्ति भवं भक्ताः, तद् आरोहयन्ति हस्तिनं हस्तिपकाः। अत्र णिच् अस्ति, परन्तु तस्य अर्थः अविवक्षितः भवति अथवा स्वार्थे भवति। यथा पूर्वं पक्षाः आसन् तद्वदेव अत्रापि। कथयति व्याख्याता, ततोऽणिजिति प्रेरणांशं परित्यज्य न्यग्भावनार्थकत्वमाश्रितात् धातोः प्रेषणविवक्षायां हेतुमण्णिजिति भावः आरोहयन्ति हस्तिनं हस्तिपकाः इति शेषः। कथयति, प्रेषणांशनिवृत्तौ णिजन्तस्य फलितम् अर्थमाह आरोहन्ति इत्यर्थः। मूले आरोहन्ति इत्यर्थः। नाम तत्र आरोहयन्ति हस्तिनं हस्तिपकाः इत्येतस्य अर्थः स एव, कः? आरोहन्ति इति। किञ्चित् विचित्रा व्यवस्था अस्ति एषा। भवन्तः पुनः पुनः श्रवणेन अथवा पुनः पुनः पठनेन एव एतां व्यवस्थाम् आत्मसात् कर्तुं शक्नुयुः। अस्तु, अग्रे कथयति, आरोहन्ति इत्यत्र आक्रमणाय हस्तिनं न्यग्भावयन्ति इति यावत्। सम्यक्। अग्रे किं कथयति तदपि पश्यामः। चतुर्थकक्ष्यामाः तत इति मूले पश्यन्तु। ततः आरोहयते, नाम यद् उदाहरणं पूर्वमुक्तं तद् उदाहरणं भवति इति भावः। किम्? आरोहयते हस्ति इति। एषा चतुर्थी कक्षा वर्तते। कथयति व्याख्याता,
अविवक्षितप्रेषणात् ण्यन्तात् प्रकृतसूत्रेण आत्मनेपदे आरोहयते इति रूपमित्यर्थः। प्रकृतसूत्रं नाम णेरणौ यत्कर्मणौ चेत् सकर्तानाध्याने। अग्रे कथयति प्रेरणांशत्यागे सति अण्यन्तस्य फलितमर्थमाह ण्यक् भवति इत्यर्थः। मूले ण्यक् भवति इत्यर्थः नाम स्वयं हस्ति अधः किञ्चित् नीचीभूय हस्तिपकान् आरोहयति इति भावः। कथयति तदेवं निवृत्तप्रेषणात् धातोः प्राकृते अर्थे णिजिष्यते इति पक्षम् आश्रित्य उदाहृतम्। अयं पक्षः ण्यन्तप्रकरणस्य अन्ते तत्र बाणप्रयोगस्य वा अथवा शिशुपालवधकाव्यस्य प्रयोगस्य वा प्रार्थितं शयनोत्थिताः प्रियं प्रार्थयन्ति शयनोत्थितं प्रियम् इति किमपि तत्र उदाहरणं दृष्टं खलु। अतः निवृत्तप्रेषणात् धातोः प्राकृते अर्थे णिजिष्यते णिच् भवति तत्र निवृत्तप्रेषणात् धातोः शुद्धेन तुल्योऽर्थः इति तत्र अस्ति। तदेव प्रकारान्तरेण अत्र उक्तं वर्तते इति भावः। णिच् अस्ति तत्र परन्तु तस्य नाम हेतुमण् सः तथापि हेत्वर्थः नाम प्रेरणार्थः तत्र न भवति। शुद्धेन धातोः एव तुल्यः अर्थः तत्र भवति इति भावः। कथयति तदेवं निवृत्तप्रेषणात् धातोः प्राकृते अर्थे णिजिष्यते इति पक्षम् आश्रित्य उदाहृतं। क्व आरोहयते ण्यक् भवति इत्यर्थः। तर्हि एतादृशः एव पक्षः दर्शयते भवः इत्यत्रापि आश्रयितुं शक्यते खलु। कः निवृत्तप्रेषणात् धातोः प्राकृतेः अर्थे णिजिष्यते। कथयति इदानीम् अध्यारोपितप्रेषणपक्षमाश्रित्य आह। तर्हि पूर्वम् अध्यारोपितप्रेषणपक्षः एव स्यात् वा इति। अस्तु पश्यामः। अध्यारोपितप्रेषणपक्षम् आश्रित्य आह यद्वेति मूले यद्वा पश्यन्ति आरोहन्ति इति प्रथमकक्षा प्राग्वत् पक्षान्तरे चिन्तनमस्ति अत्र। तत्पक्षान्तरं निवृत्तप्रेषणात् धातोः प्राकृते णिजिष्यते इत्येतस्य अपेक्षया भिन्नं भवति। किम् अध्यारोपितप्रेषणपक्षम् अध्यारोपितं प्रेषणं यस्मिन् पक्षे सः पक्षः अध्यारोपितप्रेषणपक्षः। अध्यारोप्यते तत्र प्रेषणत्वं यद्यपि प्रेषणत्वं तत्र नास्ति नाम णिच् अस्ति परन्तु णिजर्थस्तत्र नास्ति इति भावः। वस्तुतः किञ्चिदिव भेदः अधिकः कः भेदः इति तु अग्रिमविवरणपठनेनैव ज्ञास्यते। यद्वा पश्यन्ति इति मूले उक्तं खलु पश्यन्ति आरोहन्ति इति प्रथमकक्षया प्राग्वत् कथयति व्याख्याता पश्यन्ति भवं भक्ताः इति। इदानीम् उभयत्र विचारः क्रियमाणः अस्ति। एवम् उभयत्र विचारः क्रियमाणः अस्ति नाम पूर्वं यदुदाहृतं दर्शयते भवः तत्रापि अध्यारोपितप्रेषणपक्षमाश्रित्य विचारः किञ्च प्रकृतेपि आरोहयते हस्ति इत्यत्रापि अध्यारोपितप्रेषणपक्षमाश्रित्य विचारः क्रियमाणः वर्तते भावः। अतः उदाहरणद्वयस्यापि युगपत् विचारम् अग्रे इदानीं ग्रन्थकारः करिष्यति। सम्यक् कथयति पश्यन्ति भवं भक्ताः इति आरोहन्ति हस्तिनं हस्तिपका इति च कथयति। प्रथमकक्ष्या पूर्ववद् व्याख्येया इत्यर्थः। प्राग्वतपूर्वदेव अस्ति अग्रे गच्छति। द्वितीयकक्ष्यामाः सर्वाः कक्ष्याः च दृष्ट्वा अत्र अस्माकम् एषापि स्पष्टता भविष्यति यत् अध्यारोपितप्रेषणपक्षस्य कथं भेदः वर्तते निवृत्तप्रेषणाधातोः प्राकृते णिजिष्यते इति पक्षापेक्षया। अस्तु द्वितीयकक्ष्यां ततः कर्मण इति मूले पश्यामः। ततः कर्मणः एव हेतुत्वारोपान् णिच् एवं खलु कथयति दृशेः रुहेश्च नाम उदाहरणद्वयेपि प्रथमकक्षायां कर्मीभूतस्य भवस्य हस्तिनश्च प्रयोजककर्तृत्वरूपहेतुत्वारोपात् हेतुमण्णिजित्यर्थः।
सम्यक्। किं किम् उदाहरणं भवति? मूले दत्तं दर्शयति भवः, आरोहयति हस्ती, तदेव अग्रे कथयन्नस्ति व्याख्याता। दर्शयति भवः भक्तान् इति शेषः, अपि च आरोहयति हस्ती, तत्रापि हस्तीपकान् इति शेषः इति तत्रापि अवगन्तव्यम्। अग्रे किं कथयति? अग्रे कथयति तत्र पश्यतः आरोहतश्च प्रेरयति इत्यर्थः इति। तदिदं मूले एव उक्तं खलु तत्र पश्यतः आरोहतश्च प्रेरयति इत्यर्थः, एवं खलु। कथयति चाक्षुष, व्याख्यातारं पश्यामः। चाक्षुष ज्ञानविषयत्वम् आपादयतः भक्तान् भवः प्रेरयति। अग्रे न्यग्भावयतः हस्तिपान् हस्ती प्रेरयति इत्यर्थः। उभयत्र हेतुमण्णिच् वर्तते। सम्यक्। अग्रे कथयति तत्र प्रकृतिभ्यां दृशिः उहिभ्यां तत्र दर्शयति इत्यत्र दृश् धातुः प्रकृतिः, आरोहति इत्यत्र आरोहयति, एवम् आरोहयति इत्यत्र आङ्गुपसर्गपूर्वक रुह इति प्रकृतिः। अतः तत् कथयति तत्र प्रकृतिभ्यां दृशिरुहिभ्याम् एकैकं प्रेरणं, णिचा तु तद्विषयकम् एकैकं प्रेरणान्तरं प्रतीयते इति स्थितिः, एवं खलु। ततः अग्रे कथयति इति तृतीयकक्ष्यायाः एषा स्थितिः अत्र स्फुटीकृता। अधुना अग्रे कथयति चतुर्थकक्ष्यामाः ततो णिज्भ्याम् इति। मूले पश्यन्तु। ततो णिज्भ्यां प्रकृतिभ्यां णिज्भ्यां तत्प्रकृतिभ्यां च उपात्तयोः द्वयोरपि प्रेषणयोः त्यागे, उभयोः त्यागः क्रियते, तदपि विवक्षाधीनमेव। त्यागे दर्शयते आरोहयते इत्युदाहरणम्। अर्थः प्राग्वत्, अर्थस्तु पूर्वदेव भवति इति भावः। व्याख्यातारं पश्यामः। हेतुमण्णिज्भ्यां प्रकृतिभूत हेतुमण्णिज्भ्यां तत्प्रकृतिभूतदृशिरुहिभ्यां च उपात्तयोः प्रेरणयोः त्यागे सति चाक्षुषज्ञानविषयो भवति भवः इति, एवं खलु। न्यग्भवति हस्तीति चार्थः पर्यवस्यति उदाहरणान्तरे, नाम अन्यस्मिन् उदाहरणे पर्यवस्यति। तत्र प्रकृतसूत्रेण आत्मनेपदे दर्शयते भवः आरोहयते हस्ती च सिद्धम् इत्यर्थः, एवं खलु। अग्रे कथयति पश्यन्ति भवं भक्ताः इति आरोहन्ति हस्तिनं हस्तिपका इति च प्रथमकक्षायां कर्मणोः भवस्य हस्तिनश्च तृतीयकक्षायां कर्तृत्वात् प्रथमकक्ष्यायाम् अणौ या क्रिया तस्याः एव अत्र तृतीयकक्ष्यायां सत्त्वात् च इति तृतीयकक्ष्यायाम् उदाहरणे सूत्रप्रवृत्तिरुपपाद्या। न च प्रथमकक्ष्यायां चाक्षुषज्ञानविषयं कुर्वन्ति इति न्यग्भावयन्ति इति प्रकृत्युपात्तस्य प्रेषणांशस्य तृतीयकक्षायां त्यागात् अणौ या क्रिया सैव चेत् अण्यन्तेन उच्येत इत्यंशस्य कथं प्रवृत्तिरिति वाच्यं। सैव चेत् अण्यन्तेन इत्यत्र आधिक्यमात्रं व्यवच्छिद्यते, न तु न्यूनत्वम् अपि इति अदोषात् इति कञ्चन दोषम् उद्भाव्य तस्य निरासः कृतः वर्तते। अस्तु, अग्रे कथयति ननु द्वितीयकक्ष्यायामेव कुतः न तङ् इत्यत आह अस्मिन् पक्षे द्वितीय इति। मूले अस्मिन् पक्षे यतः पूर्वं द्वितीयकक्षायाम् अस्माभिः वस्तुतः पूर्वमपि तङ् न कृतः। अस्तु, कथयति अस्मिन् पक्षे द्वितीये इति। मूले पश्यामः। अस्मिन् पक्षे द्वितीयकक्षायां न तङ्, तदेव कुत इत्यतः नाम सः तङ् कुतः न कथयति समानक्रियात्वाभावादिति। मूले उक्तं खलु समानक्रियात्वाभावात् णिजर्थस्य आधिक्यात्। णिजर्थः नाम हेतुमण्णौ अयं विचारः
क्रियमाणः अस्ति खलु अस्माभिः। तत्र कथ्यते द्वितीयकक्ष्यायाम् अणौ या क्रिया सैव चेत् ण्यन्तेन उच्येत इत्यंशस्य अभावादिति यावत् तदेवोपपादयति णिजर्थस्य इति मूलयुक्तमेव खलु। णिजर्थस्य आधिक्यात् नाम तत्र णिजर्थः अधिकः भवति, णिजर्थस्य आधिक्यं तत्र वर्तते इति भावः। एवं खलु इति अत्र कश्चन भवति विशेषः। एवं खलु नाम तदेव यथा चतस्रः कक्ष्याः प्राक्तन उदाहरणे अत्र दृष्टाः तद्वदेव अत्रापि चतस्रः कक्ष्याः कृताः। एवं खलु लक्ष्यं तु तदेव नाम सूत्रेण प्रकृते आत्मनेपदविधानम् इति भावः। ततः अधुना अग्रे अस्माभिः पठनीयं वर्तते। अग्रे मूले तावत् प्रत्युदाहरणविचारः वर्तते, परन्तु ततः पूर्वं व्याख्याता स्वपक्षादपि एकं प्रत्युदाहरणम् अथवा दलकृत्यम् उपस्थापयन् अस्ति। तद्दलकृत्यम् अधुना वयं पश्यामः। पृच्छति णेरिति किम्, णेः इति कुत उच्यते? इति चेत् पश्यति आरोहति इति निवृत्तप्रेषणान् मा भूत्। निवृत्तप्रेषणात् धातोः शुद्धेन तुल्यार्थः इति। यद्यपि अत्र तु णिचः विषयः नास्ति, निवृत्तप्रेषण नाम प्रेषणांशत्यागे एवं खलु, प्रेषणांशत्यागे इति भावः। निवृत्तप्रेषणादेव तत्र न भवेत् किम् आत्मनेपदविधानं प्रेषणांशत्यागे पश्यति भवः इत्युक्तं खलु। एवम् आरोहति इत्यपि अग्रे पठितं खलु। आरोहति हस्ति तत्र निवृत्तप्रेषण नाम प्रेषणांशत्यागे सत्येव तत्र न भवेत् इति। अपि च प्रेषणांशत्यागः अत्र लाक्षणिकः, लक्षणया प्रतिपाद्यते अथवा तत्र विवक्षया तद्भवति अथवा प्रेषणांशस्य अविवक्षा क्रियते। एवं खलु तदर्थं किमपि विशेषेण पृथक्तया सूत्रम् इति नास्ति, नाम प्रयोगपरिपाट्या तद् अवगन्तव्यं। तत्सर्वं पूर्वं विस्तरेण उक्तमेव। समीचीनम् इति कश्चन विशेषः। इदानीं ग्रन्थे प्रतिपाद्यमानं दरप्रयोजनं पश्यामः। तत्र कथयति व्याख्याता इङ्गितं करोति, स्मरति वनगुल्मं कोकिल इति। एवं खलु तत्र कोकिलः यः वर्तते सः वनगुल्मं स्मरति। गुल्मः वृक्षविशेषो वा? अस्य बहवः अर्थाः सन्ति, कोशः द्रष्टव्यः। अस्तु, वनगुल्मं नाम वनस्य गुल्मं नाम कदाचित् वृक्षकविशेषः अथवा क्षुपविशेषः एव विवक्षितः स्यात्। अस्तु पश्यामः। अनाध्याने किम् इति आदाय इदं प्रत्युदाहरणं तत्र उपस्थाप्यमानं वर्तते इत्यपि स्मर्तव्यम्। आध्यानञ्च उत्कण्ठापूर्वकं स्मरणम् इति खलु उच्यते। अस्तु, व्याख्याता कथयति स्मृतिविषयत्वम् आपादयति इत्यर्थः। स्मृतिविषयत्वम् आपादयति नाम प्राप्नोति अथवा उपपादयति इति भावः। कथयति पक्षद्वयेपि एषा प्रथमकक्ष्या का स्मरति वनगुल्मं कोकिलः इति प्रथमकक्ष्या एव अस्ति। पक्षद्वये नाम पक्षद्वयं यत् पूर्वम् अस्माभिः दृष्टं नाम निवृत्तप्रेषणाधातोः शुद्धेन तुल्यार्थः अथवा अन्यः कः पक्षः तत्र अध्यारोपितप्रेषणपक्षः।
पक्षद्वयेपि एषा प्रथमकक्ष्या द्वितीयतृतीयकक्षयोः अपि उपलक्षणं द्वितीयतृतीयपक्षयोः अपि उपलक्षणं भवति इति भावः। तत्र निवृत्तप्रेषणपक्षे स्मरति वनगुल्म इति द्वितीयकक्षा एवं खलु। निवृत्तप्रेषणपक्षे नाम प्रेषणांशत्यागपक्षे इति भावः। स्मरति वनगुल्म इति द्वितीया कक्षा, स्मृतिविषयो भवति इत्यर्थः। स्मरयति वनगुल्मं कोकिलः इति तृतीयकक्षा, सा मूले उक्ता एव अस्ति। स्मरयति वनगुल्मः कथयति स्मृतिविषयत्वम् आपादयति इत्यर्थः। कथयति अध्यारोपितप्रेषणपक्षे तु स्मरयति वनगुल्मः कोकिलम् इति द्वितीयकक्षा, स्मरन्तं प्रेरयति इत्यर्थः। स्मरयति वनगुल्म इति मूले अस्ति खलु, स्मरयति वनगुल्मः इति तदेव नाम अध्यारोपितप्रेषणपक्षे इदं वर्तते एवं खलु। नाम प्रेषणस्य अध्यारोपविशेषः तत्र क्रियते इति भावः। कथयति प्रत्युदाहरणमिदम् अग्रे निवृत्तप्रेषणपक्षे चतुर्थकक्ष्यैषा का निवृत्तप्रेषणपक्षे चतुर्थी कक्षा एषा का स्मरयति वनगुल्मः एवमेवं। तर्हि तु स्मरयति वनगुल्मम् इति द्वितीया कक्षा अस्ति, सा तु मूले न उक्ता वर्तते। मूले तु प्रथमा उक्ता वर्तते, अतः साक्षात् चतुर्थी कक्षा उक्ता वर्तते एवं खलु। अत एव कथयति व्याख्याता निवृत्तप्रेषणपक्षे चतुर्थकक्ष्यैषा कथयति अध्यारोपितप्रेषणपक्षे तु तृतीयकक्षा एषा बोध्या। अध्यारोपितपक्षे तु स्मरयति वनगुल्मः इति तृतीयकक्षा भवति। अग्रे कथयति तस्य अर्थोऽपि उक्तः खलु किं मूले उत्कण्ठापूर्वकस्मृतौ विषयो भवति इत्यर्थः। कः वनगुल्मः कथयति व्याख्याता स्मृ आध्याने इति घाटादिकत्वेन नाम घटादिषु अन्तर्भवति। मित्वात् ह्रस्वः नाम प्रकृते अन्यत् सर्वमस्ति, चतस्रः अपि कक्षाः लभ्यन्ते, अन्यत् सर्वं लभ्यते। सर्वं यद्यदपेक्षितं नाम णेरणौ यत्कर्मणौ चेत् स कर्ता। एतावतः सूत्रे यावान् भागः उक्तः वर्तते अथवा यावान् अर्थः लब्धः भवति सः सर्वोऽपि अर्थः अत्र वर्तते एवं खलु। तथापि आध्यानार्थः अत्र वर्तते। णेरणौ इत्यनेन यत् सूत्रेण यत् कार्यं कर्तव्यं तत्तु अनाध्याने सत्येव भवति। उत्कण्ठापूर्वकस्मृतेः विषयः अत्र वर्तते। उत्कण्ठापूर्वकस्मृतौ विषयो भवति इत्यर्थः इत्युक्तं। सम्यक्। एवञ्च मित्राणि व्याख्यातः अग्रे कथयन् अस्ति विस्तरस्त्वत्र प्रौढमनोरमा शब्दरत्नशब्देन्दुशेखरेष्वनुसन्धेयः। अत्र अस्माभिः यदि एवं चिन्त्येत नाम अत्रैव विस्तरः वर्तते इति चेत् तथा न, इतोपि विस्तरः वर्तते क्व एतेषु उद्ग्रन्थेषु खलु। अतः एतावता श्रुत्वा अत्र यथामति प्रयासः कर्तुं शक्यते अवगन्तुं। काशिकायामपि अत्र महान् विचारः अस्ति। प्रायः तत्रत्याः एव विचाराः अत्र सर्वेपि सन्ति इत्येव वक्तव्यम् एवं खलु। तथापि सामान्येन तत्र सूत्रेण कथम् आत्मनेपदविधानं कासु अवस्थासु क्रियते इति विषयस्तु अस्माकं स्फुटः जात एव। व्याख्यागताः कदाचित् सर्वेपि विचाराः अथवा यद्यपि अतीव सरलतया एव क्रमशः एव व्याख्याता गतवान् अस्ति, अतिरिक्ततया किमपि नोक्तवान् अस्ति। पुनः पुनः चिन्तनस्य अपेक्षा अस्माकमेव वर्तते। समीचीनम्। अग्रे मूले कथयति किम् तत्र
भीष्म्योर्हेतुभये व्याख्यातं तत्पूर्वं भीषयते इत्यादि प्रयोगसाधनवेलायाम् अस्माभिः विस्तरेण तत्र पठितमेव। अग्रिमं सूत्रं वयम् अधुना पठामः। णेरणौ यत्कर्मणौ चेत् सकृतानाध्याने इति सूत्रम् अस्माभिः एतावता सम्पन्नतां नीतम्। आम्, अग्रे व्याख्याता इङ्गितं करोति। गृधिवन्त्योः मूले पश्यामश्चेत् गृधिवन्त्योः प्रलम्भने इति भवति सूत्रम्। तत्र गृधिवन्त्योः इति षष्ठी विभक्तिः भवति। पञ्चम्यर्थे षष्ठी अस्ति एषा। प्रलम्भने इति सप्तम्यन्तं, सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र प्रकृते अनुदात्तङ्गित आत्मनेपदमित्यतः आत्मनेपदमित्यनुवर्तते। णेरणौ यत्कर्मणौ चेत् सकृतानाध्याने इत्यतः णेः इति च अनुवर्तते। किं कथयति व्याख्याता इति पश्यामः। प्रलम्भनं प्रतारणमिति मत्वा आह। मत्वा इति अस्ति एवं खलु, गत्वा इति नास्ति। तत्र मम किञ्चित् मिस्प्रिण्ट् जातमस्ति। अस्तु, मत्वा आह प्रतारणे वृत्तिः। मूले पश्यन्तु। प्रतारणे अर्थे ण्यन्ताभ्याम् आभ्यां प्रागवत् नाम आत्मनेपदं भवति इति भावः। एवं खलु। गृधु अभिकाङ्क्षायाम् इति एकः धातुः भवति। गृधि अर्थात् गृधु अभिकाङ्क्षायां। वञ्चु प्रलम्भने इति च भवति। एवं खलु। तत्र प्रतारणे वृत्तिः इति मूले प्रतारणे वृत्तिः इति तु नोक्तं खलु, प्रतारणे इति उक्तं। नाम प्रतारणे अर्थे ण्यन्ताभ्याम् आभ्यां प्राग्वत् नाम पूर्ववत् आत्मनेपदप्रत्ययो भवति इति भावः। अस्तु, आदौ अत्र उदाहरणानि पश्यामः। अनयोः उदाहरणयोः च सर्वेषु लकारेषु रूपाणि वदामः। ततः परम् अग्रिममपि विषयं पश्यामः। तत्र माणवकं गर्धयते, एवं खलु। अत्र णिचि लघुपदगुणे च सति गर्धि इति धातुः ण्यन्तः सिद्धः भवति। अत्र लटि परस्मैपदपक्षे गर्धयते, गर्धयेते, गर्धयन्ते, गर्धयसे, गर्धयेथे, गर्धयध्वे, गर्धये, गर्धयावहे, गर्धयामहे, लिटि। गर्धयाञ्चक्रे, गर्धयाञ्चक्राते, गर्धयाञ्चक्रिरे, गर्धयाञ्चक्रिषे, गर्धयाञ्चक्राथे, गर्धयाञ्चक्रिड्वे, गर्धयाञ्चक्रे, गर्धयाञ्चक्रिवहे, गर्धयाञ्चक्रिमहे। अपि च तत्र असिलिटि नैव, ततः पूर्वं भुविलिटि। वञ्चयामास, वञ्चयामासतुः, वञ्चयामासुः, वञ्चयामासिथ, वञ्चयामासतुः, वञ्चयामास, वञ्चयामास, वञ्चयामासिव, वञ्चयामासिम। लुटि। वञ्चयिता, वञ्चयितारौ, वञ्चयितारः, वञ्चयितासे, वञ्चयितासाथे, वञ्चयिताध्वे, वञ्चयिताहे, वञ्चयितास्वहे, वञ्चयितास्महे। लृटि। वञ्चयिष्यते, वञ्चयिष्येते, वञ्चयिष्यन्ते, वञ्चयिष्यसे, वञ्चयिष्येथे, वञ्चयिष्यध्वे, वञ्चयिष्ये, वञ्चयिष्यावहे, वञ्चयिष्यामहे। लोटि। वञ्चयतां, वञ्चयेतां, वञ्चयन्तां, वञ्चयस्व, वञ्चयेथां, वञ्चयध्वं, वञ्चयै, वञ्चयावहै, वञ्चयामहै। लङि। अवञ्चयता, अवञ्चयेताम्, अवञ्चयन्त, अवञ्चयथाः, अवञ्चयेथाम्, अवञ्चयध्वम्, अवञ्चये, अवञ्चयावहि, अवञ्चयामहि। विधिलिङि। वञ्चयेत, वञ्चयेयातां, वञ्चयेरन्, वञ्चयेथाः, वञ्चयेयाथां, वञ्चयेध्वम्, वञ्चयेय, वञ्चयेवहि, वञ्चयेमहि। आशीर्लिङि। वञ्चयीषीष्ट, वञ्चयीषीयास्तां, वञ्चयीषीरन्, वञ्चयीषीष्ठाः, वञ्चयीषीयास्थां, वञ्चयीषीध्वम्,
वञ्चयीषीय वञ्चयीषीवहि वञ्चयीषीमहि। ततः लुङि अववञ्चत् अववञ्चताम् अववञ्चन् अववञ्चः अववञ्चतम् अववञ्चत अववञ्चम् अववञ्चाव अववञ्चाम। विधिलिङि क्षन्तव्य लृङि अवञ्चयिष्यत अवञ्चयिष्येताम् अवञ्चयिष्यन्त अवञ्चयिष्यथाः अवञ्चयिष्येथाम् अवञ्चयिष्यध्वम् अवञ्चयिष्ये अवञ्चयिष्यावहि अवञ्चयिष्यामहि। सम्यक्। ततः अग्रे पश्यामः रूपाणि। अग्रे के विचाराः सन्ति इति पश्यामः। तत्र अत्र एतत् सूत्रस्य प्रत्युदाहरणदर्शनात् पूर्वं मम अधुना स्मरणे आगतं, वयं गतसूत्रस्य सिद्धान्तेषु तथा विरमणं कृतवन्तः। तत्र अस्माकं सिद्धान्तेषु सर्वेषु लकारेषु क्रियापदानां विस्मरणमेव जातम्। अतः वयं गृधिवञ्चयोः प्रलम्बने इत्येतस्य प्रलम्बने किमिति प्रत्युदाहरणविचारात् पूर्वम् एकवारं केवलं दर्शयते आरोहयते इति यदुदाहरणं भवः दर्शयते इति आरोहयते हस्ति इति च यदुदाहरणं दृष्टं तस्य आत्मनेपदे रूपाणि वदामः तावदेव। ण्यन्तयोः तावदेव। अस्तु, तत्र दृशधातोः ण्यन्तात् वदामः आदौ। लटि दर्शयते दर्शयेते दर्शयन्ते दर्शयसे दर्शयेथे दर्शयध्वे दर्शये दर्शयावहे दर्शयामहे। लिटि दर्शयाञ्चक्रे दर्शयाञ्चक्राते दर्शयाञ्चक्रिरे दर्शयाञ्चक्रिषे दर्शयाञ्चक्राथे दर्शयाञ्चक्रिड्वे दर्शयाञ्चक्रे दर्शयाञ्चक्रिवहे दर्शयाञ्चक्रिमहे। भुवि लिटि दर्शयां बभूव दर्शयां बभूवतुः दर्शयां बभूवुः दर्शयां बभूविथ दर्शयां बभूवथुः दर्शयां बभूव दर्शयां बभूव दर्शयां बभूविव दर्शयां बभूविम। ततः लुटि दर्शयिता दर्शयितारौ दर्शयितारः दर्शयितासे दर्शयितासाथे दर्शयिताद्वे दर्शयिताहे दर्शयितास्वहे दर्शयितास्महे। लृटि दर्शयिष्यते दर्शयिष्येते दर्शयिष्यन्ते दर्शयिष्यसे दर्शयिष्येथे दर्शयिष्यद्वे दर्शयिष्ये दर्शयिष्यावहे दर्शयिष्यामहे। लोटि दर्शयतां दर्शयेतां दर्शयन्तां दर्शयस्व दर्शयेथां दर्शयध्वं दर्शयै दर्शयावहै दर्शयामहै। लङि अदर्शयत अदर्शयेताम् अदर्शयन्त अदर्शयथाः अदर्शयेथाम् अदर्शयध्वम् अदर्शये अदर्शयावहि अदर्शयामहि। विधिलिङि दर्शयेत दर्शयेयातां दर्शयेरन् दर्शयेथाः दर्शयेयाथां दर्शयेध्वं दर्शयेय दर्शयेवहि दर्शयेमहि। आशीलिङि दर्शयीषीष्ठ दर्शयीषीयास्तां दर्शयीषीरन् दर्शयीषीष्ठाः दर्शयीषीयास्थां दर्शयीषीढ्वं दर्शयीषीय दर्शयीषीवहि दर्शयीषीमहि। लृङि अदर्शयिष्ट अदर्शयिषाताम् अदर्शयिषत अदर्शयिष्ठाः अदर्शयिषाथाम् अदर्शयिढ्वम् अदर्शयिषि अदर्शयिष्वहि अदर्शयिष्महि। ततः लृङि अदर्शयिष्यत अदर्शयिष्येताम् अदर्शयिष्यन्त अदर्शयिष्यथाः अदर्शयिष्येथाम् अदर्शयिष्यध्वम् अदर्शयिष्ये अदर्शयिष्यावहि अदर्शयिष्यामहि। आङ् उपसर्गपूर्वकरूहधातोः अपि णन्तादात्मनेपदे रूपाणि वदामः। आरोहयते आरोहयेते आरोहयन्ते आरोहयसे आरोहयेथे आरोहयध्वे आरोहये आरोहयावहे आरोहयामहे। लिटि आरोहयाञ्चक्रे आरोहयाञ्चक्राते आरोहयाञ्चक्रिरे आरोहयाञ्चकृषे आरोहयाञ्चक्राथे आरोहयाञ्चकृड्वे आरोहयाञ्चक्रे आरोहयाञ्चकृवहे आरोहयाञ्चकृमहे। भुवि लिटि आरोहयां बभूव आरोहयां बभूवतुः आरोहयां बभूवुः आरोहयां बभूविथ आरोहयां बभूवथुः आरोहयां बभूव आरोहयां बभूव आरोहयां बभूविव आरोहयां बभूविम। लुटि आरोहयिता आरोहयितारौ आरोहयितारः आरोहयितासे आरोहयितासाथे आरोहयिताद्वे आरोहयिताहे आरोहयितास्वहे आरोहयितास्महे। लृटि आरोहयिष्यते आरोहयिष्येते आरोहयिष्यन्ते आरोहयिष्यसे आरोहयिष्येथे आरोहयिष्यद्वे आरोहयिष्ये आरोहयिष्यावहे आरोहयिष्यामहे। लोटि आरोहयताम् आरोहयेताम् आरोहयन्ताम् आरोहयस्व आरोहयेथाम् आरोहयध्वम् आरोहयै आरोहयावहै आरोहयामहै। लङि आरोहयत आरोहयेताम् आरोहयन्त आरोहयथाः आरोहयेथाम् आरोहयध्वम्
आरोहये आरोहयावहि आरोहयामहि विधिलिङ्गि आरोहयेत आरोहयेयाताम् आरोहयेरन् आरोहयेथाः आरोहयेयाथाम् आरोहयेध्वम् आरोहयेय आरोहयेवहि आरोहयेमहि आशीर्लिङ्गि आरोहयीषीष्ट आरोहयीषीयास्ताम् आरोहयीषीरन् आरोहयीषीष्ठाः आरोहयीषीयास्ताम् आरोहयीषीढ्वम् आरोहयीषीय आरोहयीषीवहि आरोहयीषीमहि लुङि आरोहयिष्ट आरोहयिषाताम् आरोहयिषत आरोहयिष्ठाः आरोहयिषाथाम् आरोहयिढ्वम् आरोहयिषि आरोहयिष्वहि आरोहयिष्महि लृङि आरोहयिष्यत आरोहयिष्येताम् आरोहयिष्यन्त आरोहयिष्यथाः आरोहयिष्येथाम् आरोहयिष्यध्वम् आरोहयिष्ये आरोहयिष्यावहि आरोहयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। समीचीनम्। अधुना वयं तत्र घृतिवञ्चयोः प्रलम्भने इत्येतस्य सूत्रस्य तत्र प्रत्युदाहरणविचारं कुर्मः। कथयति प्रलम्भने किं प्रलम्भनार्थे इत्युक्तं खलु घृतिवञ्चयोः प्रलम्भने अपि तत्र उक्तं प्रलम्भनमपि प्रतारणम् एव भवति प्रलम्भनं प्रतारणं भवति इत्युक्तम् अतः प्रलम्भने इति कुतः उच्यते कथयति श्वानं गर्धयति एवं खलु अत्र प्रलम्भनार्थः नास्ति प्रतारणार्थः नास्ति अतः कृत्वा प्रकृते तत्र आत्मनेपदमपि न भवति परस्मैपदत्वमेव भवति णन्तात् गर्धयति इति लभ्यते रूपाणि वदामः लटि गर्धयति गर्धयतः गर्धयन्ति गर्धयसि गर्धयथः गर्धयथ गर्धयामि गर्धयावः गर्धयामः लिटि गर्धयाञ्च तत्र क्रीलिटि गर्धयाञ्चकार गर्धयाञ्चक्रुतुः गर्धयाञ्चक्रुः गर्धयाञ्चकृथ गर्धयाञ्चक्रथुः गर्धयाञ्चक्र गर्धयाञ्चकार गर्धयाञ्चक्र गर्धयाञ्चकृव गर्धयाञ्चकृम भूलिटि गर्धयां बभूव गर्धयां बभूवतुः गर्धयां बभूवुः गर्धयां बभूविथ गर्धयां बभूवथुः गर्धयां बभूव गर्धयां बभूव गर्धयां बभूविव गर्धयां बभूविम। समीचीनं। ततः अग्रे भवति तत्र असिलिटि गर्धयामास गर्धयामासतुः गर्धयामासुः गर्धयामासिथ गर्धयामासथुः गर्धयामास गर्धयामास गर्धयामासिव गर्धयामासिम। समीचीनं। लुटि गर्धयिता गर्धयितारो गर्धयितारः गर्धयितासे गर्धयितासि गर्धयितास्थः गर्धयितास्थ गर्धयितास्मि गर्धयितास्वः गर्धयितास्मः। मूले इदमपि उक्तं खलु अभिकाङ्क्षाम् अस्य उत्पादयति इत्यर्थः किमपि प्रदर्श्य मांसखण्डं रोटिकां मधुरम् अथवा किमपि प्रदर्श्य तस्मिन् लोभम् उत्पादयति। अस्तु लुटि उक्तानि खलु अग्रे लृटि वदिष्यामः गर्धयिष्यति गर्धयिष्यतः गर्धयिष्यन्ति गर्धयिष्यसि गर्धयिष्यत्थः गर्धयिष्यथ गर्धयिष्यामि गर्धयिष्यावः गर्धयिष्यामः। ततः लोटि वदामः लृटि उक्तानि अधुना लोटि गर्धयतु गर्धयतात् गर्धयतां गर्धयन्तु गर्धय गर्धयतात् गर्धयतं गर्धयत गर्धयानि गर्धयाव गर्धयाम। लङि अगर्धयत् अगर्धयताम् अगर्धयन् अगर्धयः अगर्धयतं अगर्धयत अगर्धयम् अगर्धयाव अगर्धयाम। ततः विधिलिङि गर्धयेत् गर्धयेतां गर्धयेयुः गर्धयेः गर्धयेतं गर्धयेत गर्धयेयं गर्धयेव गर्धयेम। आशीर्लिङि गर्ध्यात् गर्ध्यास्तां गर्ध्यासुः गर्ध्याः गर्ध्यास्तं गर्ध्यास्त गर्ध्यासं गर्ध्यास्व गर्ध्यास्म। लुङि अगर्धिष्ठ नैव अगर्धयिष्ठ अगर्धयिषाताम् अगर्धयिषत अगर्धयिष्ठाः अगर्धयिषाताम् अगर्धयिष्ठुम् अगर्धयिषि अगर्धयिष्वहि अगर्धयिष्महि। लृङि अगर्धयिष्यत नैव अगर्धयिष्यत् अगर्धयिष्यताम् अगर्धयिष्यन् अगर्धयिष्यः अगर्धयिष्यतम् अगर्धयिष्यत अगर्धयिष्यम् अगर्धयिष्याव अगर्धयिष्याम इति
इमानि अत्रत्यानि रूपाणि भवन्ति। सम्यक्। अधुना अग्रे पश्यामः। तत्र व्याख्याता नैव मूले अग्रे उच्यते अहिं वञ्चयति। घृतिवञ्चो प्रलम्बने वञ्चि वञ्चु प्रलम्बने इत्यस्ति खलु। पूर्वं तु प्रतारणार्थे एव आत्मनेपदं भवति इत्युक्तं, प्रलम्बनं प्रतारणम्। अधुना तु अहिं वञ्चयति नाम कोऽर्थः? वर्जयति इत्यर्थः। अत्र वर्जनार्थः स्वीकृतः, प्रतारणार्थः नास्ति इति कृत्वा प्रकृते आत्मनेपदत्वं न भवति, परस्मैपदत्वमेव भवति इति भावः। एवं खलु। अतः अस्य अधुना रूपाणि वदामः। तत्र परस्मैपदपक्षे लटि वञ्चयति वञ्चयतः वञ्चयन्ति वञ्चयसि वञ्चयत्थः वञ्चयथ वञ्चयामि वञ्चयावः वञ्चयामः। सम्यक्। लिटि तत्रापि क्रीडिटि वञ्चयाञ्चकार वञ्चयाञ्चक्रतुः वञ्चयाञ्चक्रुः वञ्चयाञ्चकर्थ वञ्चयाञ्चक्रतुः वञ्चयाञ्चक्र वञ्चयाञ्चकार वञ्चयाञ्चक्र वञ्चयाञ्चकृव वञ्चयाञ्चकृम। भुविलिटि वञ्चयां बभूव वञ्चयां बभूवतुः वञ्चयां बभूवुः वञ्चयां बभूविथ वञ्चयां बभूवतुः वञ्चयां बभूव वञ्चयां बभूव वञ्चयां बभूविव वञ्चयां बभूविम। समीचीनं। ततः असिलिटि वञ्चयामास वञ्चयामासतुः वञ्चयामासुः वञ्चयामासिथ वञ्चयामासतुः वञ्चयामास वञ्चयामास वञ्चयामासिव वञ्चयामासिम। लुटि वञ्चयिता वञ्चयितारौ वञ्चयितारः वञ्चयितासि वञ्चयितास्थः वञ्चयितास्थ वञ्चयितास्मे वञ्चयितास्वः वञ्चयितास्मः। लृटि वञ्चयिष्यति वञ्चयिष्यतः वञ्चयिष्यन्ति वञ्चयिष्यसि वञ्चयिष्यत्थः वञ्चयिष्यथः वञ्चयिष्यामि वञ्चयिष्यावः वञ्चयिष्यामः। लोटि वञ्चयतु वञ्चयतात् वञ्चयतां वञ्चयन्तु वञ्चय वञ्चयतात् वञ्चयतं वञ्चयत वञ्चयानि वञ्चयाव वञ्चयाम। लङि अवञ्चयत् अवञ्चयताम् अवञ्चयन् अवञ्चयः अवञ्चयतम् अवञ्चयत अवञ्चयम् अवञ्चयाव अवञ्चयाम। विधिलिङि वञ्चयेत् वञ्चयेतां वञ्चयेयुः वञ्चयेह वञ्चयेतं वञ्चयेत वञ्चयेयं वञ्चयेव वञ्चयेम। आशिलिङि वञ्च्यात् वञ्च्यास्थां वञ्च्यासुः वञ्च्याः वञ्च्यास्तं वञ्च्यास्त वञ्च्यासं वञ्च्यास्व वञ्च्यास्म। लुङि अवञ्चयिष्ट अवञ्चयिषाताम् अवञ्चयिषत अवञ्चयिष्ठाः अवञ्चयिषाथाम् अवञ्चयिष्ठुम् अवञ्चयिषि अवञ्चयिष्वहि अवञ्चयिष्महि। लृङि अवञ्चयिष्यत् अवञ्चयिष्यताम् अवञ्चयिष्यन् अवञ्चयिष्यः अवञ्चयिष्यतम् अवञ्चयिष्यत अवञ्चयिष्यम् अवञ्चयिष्याव अवञ्चयिष्याम इति इमानि अत्र रूपाणि भवन्ति। अग्रे कथयति मूले लियस्सम्माननशालीनीकरणयोश्च व्याख्यातं सूत्रक्रमानुरोधेन कथयन्नस्ति। सप्ततितमं सूत्रं भवति। एकसप्ततितमम् अग्रे पठनीयं वर्तते। इतः पूर्वम् ऊनसप्ततितमं सूत्रं घृतिवञ्चोः प्रलम्बने इति च पठितमिति भावः। भवन्तः स्मरेयुः। ण्यन्तप्रकरणे एव खलु लिङ्लिङ्गोर्ण्यन्तयोः आत्मनेपदं स्यात् कर्तृकेऽपि फले पूजाभिभवयोः प्रलम्बने च अर्थे जटाभिर्लापयते पूजामधिगच्छति इत्यादि तत्सर्वं पठितं खलु। अतः पुनः पठनीयमिति नास्ति। सम्यक्। इदानीम् अग्रिमं सूत्रं वयं पठामः। व्याख्याता इङ्गितं करोति मिथ्योपपदात्। मूले पश्यामश्चेत् मिथ्योपपदात् क्रियोऽभ्यासे इत्यस्ति सूत्रम्। सूत्रस्य पदच्छेदमादौ पश्यामः। तत्र मिथ्योपपदात् इति पञ्चम्यन्तं भवति। पञ्चमीविभक्तेः एकवचनान्तं भवति। क्रियः इत्यपि पञ्चम्यन्तं भवति। अभ्यासे इति सप्तमीविभक्तेः एकवचनान्तं भवति। णेरणौ यत्कर्मणौ चेत् सकृदानाध्याने इत्यतः णेः इत्यनुवर्तते। अनुदात्तङ्गितात्मनेपदमित्यतः आत्मनेपदमिति च अनुवर्तते।
व्याख्याता मूले कथयति णेः इत्येव। व्याख्याता कथयति अभ्यासवृत्तेः मिथ्याशब्दोपपदकात् क्रियः आत्मनेपदम् इत्यर्थः। नाम सूत्रस्य अर्थः उच्यमानः वर्तते। अभ्यासः नाम पुनः पुनः करणं, तत्र रूढ्याः सम्पादनं, तत्र उदाह्रियते। पदं मिथ्या कारयते, एवं खलु। कथयति स्वरादि दुष्टम् असकृतमुच्चारयति इत्यर्थः। स्वरादिना दुष्टं यत् पदं तत् पुनः पुनः उच्चारयति इति भावः। पदं मिथ्या कारयते तर्हि कृ धातुः णिच् कारि इति भवति। केवलम् आत्मनेपदमेव तत्र भवति इति भावः। नान्यः कश्चन धातुः नान्यः नाम परस्मैपदत्वम् अस्मिन् अर्थे न भवति। णिचश्च इति अस्ति चेदपि न भवति इति भावः। एवं खलु। अतः प्रकृते कारयते इति भवति। सम्यक्। रूपाणि वदामः, तत्र कारयते, कारयेते, कारयन्ते, कारयसे, कारयेथे, कारयध्वे, कारये, कारयावहे, कारयामहे, एवं खलु। तदनन्तरं लिटि, तत्रापि क्रीलिटि, कारयाञ्चकार, कारयाञ्चक्रतुः, कारयाञ्चक्रुः। एतत्तु आत्मनेपदं खलु। एवं कारयाञ्चक्रे, कारयाञ्चक्राते, कारयाञ्चक्रिरे, कारयाञ्चक्रिषे, कारयाञ्चक्राथे, कारयाञ्चक्रिड्वे, कारयाञ्चक्रे, कारयाञ्चक्रिवहे, कारयाञ्चक्रिमहे, एवं खलु। तदनन्तरं भुविलिटि, कारयां बभूव, कारयां बभूवतुः, कारयां बभूवुः, कारयां बभूविध, कारयां बभूवथुः, कारयां बभूव, कारयां बभूव, कारयां बभूविव, कारयां बभूविम। ततः असिलिटि, कारयामास, कारयामासतुः, कारयामासुः, कारयामासिथ, कारयामासथुः, कारयामास, कारयामास, कारयामासिव, कारयामासिम। लुटि, कारयिता, कारयितारौ, कारयितारः, कारयितासे, कारयितासाथे, कारयिताध्वे, कारयिताहे, कारयितास्वहे, कारयितास्महे। लृटि, कारयिष्यते, कारयिष्येते, कारयिष्यन्ते, कारयिष्यसे, कारयिष्येथे, कारयिष्यध्वे, कारयिष्ये, कारयिष्यावहे, कारयिष्यामहे। लोटि, कारयतां, कारयेतां, कारयन्तां, कारयस्व, कारयेथां, कारयध्वं, कारयै, कारयावहै, कारयामहै। लङि, अकारयत्, अकारयत, अकारयता, अकारयेताम्, अकारयन्त, अकारयथाः, अकारयेथाम्, अकारयध्वम्, अकारये, अकारयावहि, अकारयामहि। विधिलिङि, कारयेत, कारयेयातां, कारयेरन्, कारयेथाः, कारयेयाथां, कारयेध्वं, कारयेय, कारयेवहि, कारयेमहि। आशीलिङि, कारयिषीष्ट, कारयिषीयास्तां, कारयिषीरन्, कारयिषीष्ठाः, कारयिषीयास्थां, कारयिषीढ्वं, कारयिषीय, कारयिषीवहि, कारयिषीमहि। ततः लुङि, अचीकरता, अचीकरेतां, अचीकरन्त, अचीकरथाः, अचीकरेथां, अचीकरध्वं, अचीकरे, अचीकरावहि, अचीकरामहि। ततः लृङि, अकारयिष्यत्, अकारयिष्यता, अकारयिष्येताम्, अकारयिष्यन्त, अकारयिष्यथाः, अकारयिष्येथाम्, अकारयिष्यध्वम्, अकारयिष्ये, अकारयिष्यावहि, अकारयिष्यामहि इति अत्र रूपाणि भवन्ति। समीचीनम्। अग्रे दलकृत्यम् अत्र विचार्यमाणं वर्तते। नाम मिथ्योपपदात् इति किमर्थमुच्यते इत्येतस्मिन् विषये चर्चा भविष्यति। तां चर्चां वयम् अग्रिमे पाठे करिष्यामः। समीचीनम्। इतोपि तत्र विचाराः सन्ति अवशिष्टाः अस्मिन् प्रकरणे, आत्मनेपदप्रकरणे कानिचन सूत्राणि पठनीयानि। ततः अग्रिमं प्रकरणमपि समीपे एव अस्ति अस्माकं परस्मैपदप्रकरणम्। अस्तु, मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरति वन्तोऽष्टु यमानोऽप्यगुणो विभुर्विजयते तराम्
पूर्वार्धे कथिता स्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र तिङन्ते आत्मनेपदप्रकरणस्यास्य अस्माकं क्रमे अयं 20 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।